कलो मंद्रस्तु गंभीरे कलो मंदस्तु गंभीरे तारोत्युच्चैस्त्रयस्त्रिषु तारोत्युच्चैस्त्रयस्त्रिषु कलो मंद्रस्तु गंभीरे कलो मंदस्तु गंभीरे तारोत्युच्चैस्त्रयस्त्रिषु तारोत्युच्चैस्त्रयस्त्रिषु नृणामुरसि मध्यस्थो नीलामुरसि मध्यस्थो नृणामुरसि मध्यस्थो नीलामुरसि मध्यस्थो द्वाविंशतिविधो ध्वनिः द्वाविंशतिविधो ध्वनिः द्वाविंशतिविधो ध्वनिः द्वाविंशतिविधो ध्वनिः नृणामुरसि मध्यस्थो द्वाविंशतिविधो ध्वनिः नीलामुरसि मध्यस्थो द्वाविंशतिविधो ध्वनिः समन्द्रः कण्ठमध्यस्थः समन्द्रः कण्ठमध्यस्थः समन्द्रः कण्ठमध्यस्थः समन्द्रः कण्ठमध्यस्थः तारः शिरसि गीयते तारः शिरसि गीयते समन्द्रः कण्ठमध्यस्थः समन्द्रः कण्ठमध्यस्थः तारः शिरसि गीयते तारः शिरसि गीयते समन्द्रः कण्ठमध्यस्थः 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 तारः शिरसि गीयते समन्वितलयस्त्वेक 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 तालो वीणा तु वल्लकी तालो वीणा तु वल्लकी समन्वितलयस्त्वेक तालो वीणा तु वल्लकी समन्वितलयस्त्वेक तालो वीणा तु वल्लकी विपञ्ची सा तु तन्त्रीभिः विपञ्ची सा तु तन्त्रीभिः विपञ्ची सा तु तन्त्रीभिः विपञ्ची सा तु तन्त्रीभिः सप्तभिः परिवादिनी सप्तभिः परिवादिनी सप्तभिः परिवादिनी सप्तभिः परिवादिनी विपञ्ची सा तु तन्त्रेभिः विपञ्ची सा तु तन्त्रीभिः सप्तभिः परिवादिनी सप्तभिः परिवादिनी विपञ्ची सा तु तन्त्रेभिः सप्तभिः परिवादिनी विपञ्ची सा तु तन्त्रीभिः सप्तभिः परिवादिनी विपञ्चिः सा तु तन्त्रेभिः सप्तभिः परिवादिनी विपञ्ची सा तु तन्त्रीभिः सप्तभिः परिवादिनी ततं वीणादिकं वाद्य ततं वीणादिकं वाद्य ततं वीणादिकं वाद्य ततं वीणादिकं वाद्य मानद्धं मुरुजादिकं मानद्धं मुरजादिकं मानद्धं मुरुजादिकं मानद्धं मुरजादिकं ततं वीणादिकं वाद्य मानद्धं मुरुजादिकं ततं वीणादिकं वाद्य मानद्धं मुरजादिकं वंशादिकं तु सुशिरं वंशादिकं तु सुशिरं वंशादिकं तु सुशिरं वंशादिकं तु सुशिरं कांस्यतालादिकं घनं कांसतालादिकं घनं कांस्यतालादिकं घनं कांसतालादिकं घनं वंशादिकं तु सुशिरं कांस्यतालादिकं घनं वंशादिकं तु सुशिरं कांसतालादिकं घनं चतुर्विधमिदं वाद्यं चतुर्विधमिदं वाद्यं चतुर्विधमिदं वाद्यं चतुर्विधमिदं वाद्यं वादित्रातोद्यनामकं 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 चतुर्विधमिदं वाद्यं वादित्रातोद्यनामकं चतुर्विधमिदं वाद्यं वादित्रातोद्यनामकं चतुर्विधमिदं वाद्यं वादित्रातोद्यनामकं चतुर्विधमिदं वाद्यं वादित्रातोद्यनामकं मृदङ्गामुर्जाभेदास् मृदङ्गामुरजाभेदास् मृदङ्गामुर्जाभेदास् मृदङ्गामुरजाभेदास् त्वङ्क्यालिङ्ग्योर्ध्वकास्त्रयः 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 मृदङ्गामुर्जाभेदास्त्वङ्क्यालिङ्ग्योर्ध्वकास्त्रयः मृदङ्गामुरजाभेदास् त्वङ्क्यालिङ्ग्योर्ध्वकास्त्रयः स्याद्यसः पटहोढक्का स्याद्यसः पटहोढक्का स्याद्यसः पटहोढक्का स्याद्यसः पटहोढक्का भेरी स्त्रीदुन्दुभिः पुमान् भेरी स्त्रीदुन्दुभिः पुमान् भेरी स्त्रीदुन्दुभिः पुमान् भेरी स्त्रीदुन्दुभिः पुमान् स्याद्यसः पटहोढक्का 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 भेरी स्त्रीदुन्दुभिः पुमान्
आनकः पटः स्त्री स्यात् आनकः पटहो स्त्री स्यात् आनकः पटः स्त्री स्यात् आनकः पटहो स्त्री स्यात् कोणो वीणादिवादनं कोणो वीणादिवादनं कोणो वीणादिवादनं कोणो वीणादिवादनं आनकः पटः स्त्री स्यात् कोणो वीणादिवादनं आनकः पटहो स्त्री स्यात् कोणो वीणादिवादनं वीणादण्डः प्रबालः स्यात् वीणादण्डः प्रवालः स्यात् वीणादण्डः प्रबालः स्यात् वीणादण्डः प्रवालः स्यात् ककुभस्तु प्रसेवकः ककुभस्तु प्रसेवकः ककुभस्तु प्रसेवकः ककुभस्तु प्रसेवकः वीणादण्डः प्रबालः स्यात् ककुभस्तु प्रसेवकः वीणादण्डः प्रवालः स्यात् ककुभस्तु प्रसेवकः ककुभस्तु प्रसेवकः ककुभस्तु प्रसेवकः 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 ठीक कोलंबकस्तु कायोस्य कोलंबकस्तु कायोस्य कोलंबकस्तु कायोस्य कोलंबकस्तु कायोस्य उपनाहो निबन्धनम् उपनाहो निबन्धनम् उपनाहो निबन्धनम् उपनाहो निबन्धनम् कोलंबकस्तु कायोस्य उपनाहो निबन्धनम् कोलंबकस्तु कायोस्य उपनाहो निबन्धनम् वाद्यप्रभेदा डमरु वाद्यप्रभेदा डमरु वाद्यप्रभेदा डमरु वाद्यप्रभेदा डमरु वाद्यप्रभेदा डमरु वाद्यप्रभेदा डमरु मड्डुडिड्डिम झरझराः मड्डुडिण्डिम झरझराः मड्डुडिड्डिम झरझराः मड्डुडिण्डिम झरझराः मड्डुडिण्डिम झरझराः मड्डुडिण्डिम झरझराः मड्डुडिण्डिम झरझराः मड्डुडिण्डिम झरझराः मर्दलः पळवोन्ने च मर्दलः पळवोन्ये च मर्दलः पळवोन्ने च मर्दलः पळवोन्ये च नर्तकी लासिके समे नर्तकी लासिके समे नर्तकी लासिके समे नर्तकी लासिके समे मर्दलः पळवोन्ने च नर्तकी लासिके समे मर्दलः पळवोन्ये च नर्तकी लासिके समे विलम्बितं द्रुतं मध्यम विलम्बितं द्रुतं मध्यम विलम्बितं द्रुतं मध्यम विलम्बितं द्रुतं मध्यम तत्तमोघो घनं क्रमात् तत्त्वमोघो घनं क्रमात् तत्तमोघो घनं क्रमात् तत्त्वमोघो घनं क्रमात् विलम्बितं द्रुतं मध्यम तत्तमोघो घनं क्रमात् विलम्बितं द्रुतं मध्यम तत्त्वमोघो घनं क्रमात् तत्तमोघो घनं क्रमात् तत्त्वमोघो घनं क्रमात् तालः कालक्रियामानं कालः कालक्रियामानं तालः कालक्रियामानं कालः कालक्रियामानं लयः साम्यमथा स्त्रियां लयः साम्यमथा स्त्रियां लयः साम्यमथा स्त्रियां लयः साम्यमथा स्त्रियां तालः कालक्रियामानं लयः साम्यमथा स्त्रियां कालः कालक्रियामानं लयः साम्यमथा स्त्रियां ताण्डवं नटनं नाट्यं ताण्डवं नटनं नाट्यं ताण्डवं नटनं नाट्यं ताण्डवं नटनं नाट्यं लास्यं नृत्यं च नर्तने लास्यं नृत्यं च नर्तने ताण्डवं नटनं नाट्यं लास्यं नृत्यं च नर्तने ताण्डवं नटनं नाट्यं लास्यं नृत्यं च नर्तने तौर्यत्रिकं नृत्यगीत तौर्यत्रिकं नृत्यगीत तौर्यत्रिकं नृत्यगीत तौर्यत्रिकं नृत्यगीत वाद्यं नाट्यमिदं त्रयं वाद्यं नाट्यमिदं त्रयं वाद्यं नाट्यमिदं त्रयं वाद्यं नाट्यमिदं त्रयं तौर्यत्रिकं नृत्यगीत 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 वाद्यं नाट्यमिदं त्रयं भ्रकुंसश्च भ्रुकुंसुश्च भ्रूकुंसश्चेति नर्तकः भ्रकुंसश्च भ्रुकुंसश्च भ्रूकुंसश्चेति नर्तकः भ्रकुंसश्च भ्रुकुंसश्च भ्रकुंसश्च भ्रुकुंसश्च भ्रकुंसश्च
भ्राकुंसश्च भ्रुकुंसश्च भ्राकुंसश्च भ्रुकुंसश्च भ्रूकुंसश्चेति नर्तकः भ्रूकुंसश्चेति नर्तकः भ्रकुंसश्च भ्रुकुंसश्च भ्रूकुंसश्चेति नर्तकः भ्रकुंसश्च भ्रुकुंसश्च भ्रूकुंसश्चेति नर्तकः स्त्रीवेशधारी पुरुषो स्त्रीवेशधारी पुरुषो स्त्रीवेशधारी पुरुषो स्त्रीवेशधारी पुरुषो नाट्योक्तौ गणिकाजुका नाट्योक्तौ गणिकाजुका नाट्योक्तौ गणिकाजुका नाट्योक्तौ गणिकाजुका स्त्रीवेशधारी पुरुषो नाट्योक्तौ गणिकाजुका स्त्रीवेशधारी पुरुषो नाट्योक्तौ गणिकाजुका भग्नीपतिरावुत्तो भगनीपतिरावुत्तो भग्नीपतिरावुत्तो भगनीपतिरावुत्तो भग्नीपतिरावुत्तो भगनीपतिरावुत्तो भावो विद्वानथावुकः भावो विद्वानथावुकः भावो विद्वानथावुकः भावो विद्वानथावुकः भग्नीपतिरावुत्तो भावो विद्वानथावुकः भगनीपतिरावुत्तो भावो विद्वानथावुकः जनको युवराजस्तु जनको युवराजस्तु जनको युवराजस्तु जनको युवराजस्तु कुमारो भर्तृदारकः कुमारो भर्तृदारकः कुमारो भर्तृदारकः कुमारो भर्तृदारकः जनको युवराजस्तु कुमारो भर्तृदारकः जनको युवराजस्तु कुमारो भर्तृदारकः राजा भट्टारको देवस् राजा भट्टारको देवस् राजा भट्टारको देवस् राजा भट्टारको देवस् तत्सुता भर्तृदारिका तत्सुता भर्तृदारिका तत्सुता भर्तृदारिका तत्सुता भर्तृदारिका राजा भट्टारको देवस् तत्सुता भर्तृदारिका राजा भट्टारको देवस् तत्सुता भर्तृदारिका देवी कृताभिषेकाया देवी कृताभिषेकाय देवी कृताभिषेकाय देवी कृताभिषेकाय मितरासु तु भट्टिनी मितरासु भट्टिनी मितरासु तु भट्टिनी मितरासु भट्टिनी मितरासु तु भट्टिनी मितरासु भट्टिनी देवी कृताभिषेकाय मितरासु तु भट्टिनी देवी कृताभिषेकाय मितरासु भट्टिनी मितरासु तु भट्टिनी मितरासु भट्टिनी देवी कृताभिषेकाय मितरासु तु भट्टिनी देवी कृताभिषेकाय मितरासु भट्टिनी अब्राह्मण्यमवध्योक्तौ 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 राजस्यालस्तु राष्ट्रियः राजस्यालस्तु राष्ट्रियः राजस्यालस्तु राष्ट्रियः राजस्यालस्तु राष्ट्रियः अब्राह्मणमवध्योक्तौ राजस्यालस्तु राष्ट्रियः अब्राह्मण्यमवध्योक्तौ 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 राजस्यालस्तु राष्ट्रियः अम्बामाताथ बालास्या अम्बामाताथ बालास्य अम्बामालाथ बालास्याद् अम्बामालाथ बालास्य अम्बामालाथ बालास्याद् अम्बामाताथ बालास्य स्याद बोल देना है, स्याद दा को ले लेना इधर, और फिर वासुरार्यस्तु मारिसा इधर वा को इधर ले लेना, ठीक है भैया। अम्बामालाथ बालास्याद् अम्बामाताथ बालास्य अम्बामाताथ बालास्याद् अम्बामाताथ बालास्य वासुरार्यस्तु मारिसः वासुरायस्तु मारिसः वासुरार्यस्तु मारिसः वासुरायस्तु मारिसः वासुरार्यस्तु मारिसः वासुरायस्तु मारिसः अम्बामाताथ बालास्याद् वासुरार्यस्तु मारिसः अम्बामाताथ बालास्य वासुरायस्तु मारिसः वासुरार्यस्तु मारिसः वासुरायस्तु मारिसः वासुरार्यस्तु मारिसः वासुरायस्तु मारिसः अत्तिका भगनी ज्येष्ठा अत्तिका भगिनी ज्येष्ठा
अत्तिका भगनी ज्येष्ठा अत्तिका भगनी ज्येष्ठा निष्ठा निर्वहणे समे निष्ठा निर्वहणे समे निष्ठा निर्वहणे समे निष्ठा निर्वहणे समे अत्तिका भगनी ज्येष्ठा निष्ठा निर्वहणे समे अत्तिका भगनी ज्येष्ठा निष्ठा निर्वहणे समे हंडे हज्जे हलाह्वाने हंडे हंजे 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 हलाह्वाने नीचां चेटीं सखीं प्रति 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 अंगहारोंग विक्षेपो अंगहारोंग विक्षेपो अंगहारोंग विक्षेपो अंगहारोंग विक्षेपो व्यंजकाभिनयौ समौ व्यंजकाभिनयौ समौ व्यंजकाभिनयौ समौ व्यंजकाभिनयौ समौ अंगहारोंग विक्षेपो व्यंजकाभिनयौ समौ अंगहारोंग विक्षेपो व्यंजकाभिनयौ समौ निर्वृत्ते त्वंग सत्वाभ्याम निर्वृत्ते त्वंग सत्त्वाभ्यां निर्वृत्ते त्वंग सत्वाभ्याम निर्वृत्ते त्वंग सत्त्वाभ्यां निर्वृत्ते त्वंग सत्वाभ्याम निर्वृत्ते त्वंग सत्त्वाभ्यां द्वे त्रिस्वांगिक सात्विके द्वे त्रिस्वांगिक सात्विके द्वे त्रिस्वांगिक सात्विके द्वे त्रिस्वांगिक सात्विके निर्वृत्ते त्वंग सत्वाभ्याम द्वे त्रिस्वांगिक सात्विके निर्वृत्ते त्वंग सत्त्वाभ्यां द्वे त्रिस्वांगिक सात्विके निर्वृत्ते त्वंग सत्वाभ्याम द्वे त्रिस्वांग आंगिक सात्विके निर्वृत्ते त्वंग सत्त्वाभ्यां द्वे त्रिस्वांगिक सात्विके निर्वृत्ते त्वंग सत्वाभ्याम द्वे त्रिस्वांगिक सात्विके निर्वृत्ते त्वंग सत्त्वाभ्यां द्वे त्रिस्वांगिक सात्विके निर्वृत्ते त्वंग सत्वाभ्याम द्वे त्रिस्वांगिक सात्विके निर्वृत्ते त्वंग सत्त्वाभ्यां द्वे त्रिस्वांगिक सात्विके श्रृंगारवीर करुणाद सिंगारवीर करुणात् भूतहास्य भयानकाः भूतहास्य भयानकाः श्रृंगारवीर करुणाद भूतहास्य भयानकाः सिंगारवीर करुणात् भूतहास्य भयानकाः श्रृंगारवीर करुणाद भूतहास्य भयानकाः सिंगारवीर करुणात् भूतहास्य भयानकाः श्रृंगारवीर करुणाद भूतहास्य भयानकाः सिंगारवीर करुणात् भूतहास्य भयानकाः बिभत्स रौद्रौ च रसाः विभत्सरौद्रौ च रसाः बिभत्स रौद्रौ च रसाः विभत्सरौद्रौ च रसाः श्रृंगारः शुचिरुज्ज्वलः श्रृंगारः शुचिरुज्ज्वलः श्रृंगारः शुचिरुज्ज्वलः श्रृंगारः शुचिरुज्ज्वलः ये 8 रस हैं भैया है श्रृंगार वीर करुण अद्भुत है अद्भुत हास्य भयानक विभत्स रौद्र ये कितने रस हैं 8 रस होते हैं विभत्स रौद्र च रसाह है कि नहीं ये क्या है रस हैं। अब श्रृंगार का क्या है सबका लक्षण अब दे रहा है। श्रृंगार का क्या लक्षण है श्रृंगारः शुचिरुज्ज्वलः श्रृंगार क्या होता है शुचि होता है पवित्र होता है और उज्ज्वलः उज्ज्वल होता है। तो इस तरह से अब एक एक का क्या करेंगे उत्साहवर्धनो वीरः उत्साहवर्धक क्या होता है वीर होता है फिर करुण इस तरह सबका क्या देंगे लक्षण देंगे। तो ये 8 रस होते हैं और उनके लक्षण हैं इसको आप ध्यान से पढ़िएगा ठीक है भैया। उत्साहवर्धनो वीरः उत्साहवर्धनो वीरः उत्साहवर्धनो वीरः उत्साहवर्धनो वीरः कारुण्यं करुणा घृणा कारुण्यं करुणा घृणा उत्साहवर्धनो वीरः कारुण्यं करुणा घृणा उत्साहवर्धनो वीरः कारुण्यं करुणा घृणा विभत्स ये पूर्व वाली को एक बार और बोल दे रहा हूँ मैं विभत्स रौद्रौ च रसाः श्रृंगारः शुचिरुज्ज्वलः विभत्स रौद्रौ च रसाः विभत्स रौद्रौ च रसाः श्रृंगारः शुचिरुज्ज्वलः श्रृंगारः शुचिरुज्ज्वलः। विभत्स रौद्रौ च रसाः श्रृंगारः शुचिरुज्ज्वलः। अब आगे नीचे वाले में चलते हैं भैया। उत्साहवर्धनो वीरः कारुण्यं करुणा घृणा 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 कृपा दयानुकंपा स्यात् कृपा दयानुकंपा स्यात्
कृपादयानुकंपास्या कृपादयानुकंपास्य दनुक्रोशोऽप्यथो हसः धनुक्रोशोऽप्यथो हसः दनुक्रोशोऽप्यथो हसः धनुक्रोशोऽप्यथो हसः कृपादयानुकंपास्या दनुक्रोशोऽप्यथो हसः कृपादयानुकंपास्य धनुक्रोशोऽप्यथो हसः कृपादयानुकंपास्या दनुक्रोशोऽप्यथो हसः कृपादयानुकंपास्य धनुक्रोशोऽप्यथो हसः हासो हास्यञ्च बीभत्सम् हासो हास्यञ्च बीभत्सम् हासो हास्यञ्च बीभत्सम् हासो हास्यञ्च बीभत्सम् विकृतं त्रिस्विदं द्वयम् विकृतं त्रिस्विदं द्वयम् विकृतं त्रिस्विदं द्वयम् विकृतं त्रिस्विदं द्वयम् हासो हास्यञ्च बीभत्सं विकृतं त्रिस्विदं द्वयम् हासो हास्यञ्च बीभत्सम् विकृतं त्रिस्विदं द्वयम् विस्मयोद्भुतमाश्चर्यम् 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 चित्रमप्यथ भैरवम् चित्रमप्यथ भैरवम् चित्रमप्यथ भैरवम् चित्रमप्यथ भैरवम् विस्मयोद्भुतमाश्चर्यम् चित्रमप्यथ भैरवम् विस्मयोद्भुतमाश्चर्यम् चित्रमप्यथ भैरवम् दारुणं भीषणं भीष्मम् दारुणं भीषणं भीष्मम् घोरं भीमं भयानकम् घोरं भीमं भयानकम् दारुणं भीषणं भीष्मम् दारुणं भीषणं भीष्मम् घोरं भीमं भयानकम् घोरं भीमं भयानकम् दारुणं भीषणं भीष्मं घोरं भीमं भयानकम् दारुणं भीषणं भीष्मं घोरं भीमं भयानकम् भयंकरं प्रतिभयम् भयंकरं प्रतिभयम् भयंकरं प्रतिभयम् भयंकरं प्रतिभयम् रौद्रं तूग्रममीत्रिषु रौद्रं तूग्रममीत्रिषु रौद्रं तूग्रममीत्रिषु रौद्रं तूग्रममीत्रिषु भयंकरं प्रतिभयम् रौद्रं तूग्रममीत्रिषु भयंकरं प्रतिभयं रौद्रं तूग्रममीत्रिषु चतुर्दशदरस्त्रासो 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 भीतिर्भिः साध्वसंभयम् भीतिर्भिः साध्वसंभयम् भीतिर्भिः साध्वसंभयम् भीतिर्भिः साध्वसंभयम् चतुर्दशदरस्त्रासो भीतिर्भिः साध्वसंभयम् चतुर्दशदरस्त्रासो भीतिर्भिः साध्वसंभयम् चतुर्दशदरस्त्रासो भीतिर्भिः साध्वसंभयम् चतुर्दशदरस्त्रासो भीतिर्भिः साध्वसंभयम् विकारो मानसो भावो विकारो मानसो भावो विकारो मानसो भावो विकारो मानसो भावो नुभावो भावबोधकः नुभावो भावबोधकः नुभावो भावबोधकः नुभावो भावबोधकः विकारो मानसो भावो नुभावो भावबोधकः विकारो मानसो भावो नुभावो भावबोधकः गर्वोऽभिमानोऽहङ्कारो गर्वोऽभिमानो अहङ्कारो गर्वोऽभिमानोऽहङ्कारो गर्वोऽभिमानो अहङ्कारो मानश्चित्तसमुन्नतिः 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 गर्वोऽभिमानोऽहङ्कारो मानश्चित्तसमुन्नतिः गर्वोऽभिमानो अहङ्कारो मानश्चित्तसमुन्नतिः दर्पोवलेपोऽष्टम्भश्चित्तोद्रेकः स्मयो मदः दर्पो वलेपो वष्टम्भश्चित्रोद्रेकः स्मयो मदः चित्तोद्रेकः स्मयो मदः चित्तोद्रेकः स्मयो मदः दर्पोवलेपोऽष्टम्भश्चित्तोद्रेकः स्मयो मदः दर्पो वलेपो वष्टम्भश्चित्रोद्रेकः स्मयो मदः अनादरः परिभवः अनादरः परिभवः अनादरः परिभवः अनादरः परिभवः परिभावस्तिरस्क्रिया परिभावस्तिरस्क्रिया अनादरः परिभवः परिभावस्तिरस्क्रिया अनादरः परिभवः परिभावस्तिरस्क्रिया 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 अनादरः परिभवः परिभावस्तिरस्क्रिया अनादरः परिभवः परिभावस्तिरस्क्रिया रीढावमाननावज्ञा क्रीडावमाननावज्ञा रीढावमाननावज्ञा क्रीडावमाननावज्ञा वलेहनमसूर्क्षणम् वहेलनमसूर्क्षणम् वलेहनमसूर्क्षणम् वहेलनमसूर्क्षणम्
वलेहनम वलेहन मसूर क्षणम है, मसूर क्षणम। तो रीढ़ावमाननावज्ञा वलेहन मसूर क्षणम। क्रीडावमाननावज्ञा वहेलनमसूर्षणम् मंदाक्षम ह्रीस्त्रपाव्रीडा मन्दाक्षं ह्रीस्त्रपाव्रीडा मंदाक्षम ह्रीस्त्रपाव्रीडा मन्दाक्षं ह्रीस्त्रपाव्रीडा लज्जासा पत्रपान्यतः लज्जासा पत्रपान्यतः लज्जासा पत्रपान्यतः लज्जासा पत्रपान्यतः मंदाक्षम ह्रीस्त्रपाव्रीडा लज्जासा पत्रपान्यतः मन्दाक्षं ह्रीस्त्रपाव्रीडा लज्जासा पत्रपान्यतः मंदाक्षम ह्रीस्त्रपाव्रीडा लज्जासा पत्रपान्यतः मन्दाक्षं ह्रीस्त्रपाव्रीडा लज्जासा पत्रपान्यतः मंदाक्षम ह्रीस्त्रपाव्रीडा लज्जासा पत्रपान्यतः मन्दाक्षं ह्रीस्त्रपाव्रीडा लज्जासा पत्रपान्यतः शांतिस्तितिक्षा भिद्यातु शान्तिस्थितिच्छा विद्यातु शांतिस्तितिक्षा भिद्यातु शान्तिस्थितिच्छा विद्यातु परस्य विषये स्पृहा परस्य विषये स्प्रिया परस्य विषये स्पृहा परस्य विषये स्प्रिया शांतिस्तितिक्षा भिद्यातु परस्य विषये स्पृहा शान्तिस्थितिच्छा विद्यातु परस्य विषये स्प्रिया अशांतिरीर्ष्यासूयातु अशान्तिरीर्ष्या सूर्यातु अशांतिरीर्ष्यासूयातु अशान्तिरीर्ष्या सूर्यातु दोषारोपो गुणेष्वपि दोषारोपो गुणेष्वपि दोषारोपो गुणेष्वपि अशांतिरीर्ष्यासूयातु अशान्तिरीर्ष्या सूर्यातु दोषारोपो गुणेष्वपि दोषारोपो गुणेष्वपि दोषारोपो गुणेष्वपि दोषारोपो गुणेष्वपि असूया किसको कहते हैं? दोषा गुण में भी जो दोष का आरोप कर दे, गुणेश्वपि दोषारोपः है कि नहीं? असूया गुणेश्वपि दोषारोपः असूया, जो गुण में भी दोष का आरोप करे उसको क्या कहते हैं? असूया। तो अशांतिरीर्ष्यासूयातु दोषारोपो गुणेष्वपि अशान्तिरीर्ष्या सूर्यातु दोषारोपो गुणेष्वपि दोषारोपो गुणेष्वपि दोषारोपो गुणेष्वपि अशांतिरीर्ष्यासूयातु दोषारोपो गुणेष्वपि अशान्तिरीर्ष्या सूर्यातु दोषारोपो गुणेष्वपि वैरम विरोधो विद्वेषो वैरं विरोधो विद्वेषो वैरम विरोधो विद्वेषो वैरं विरोधो विद्वेषो मन्युषो कौतुसुक स्त्रियां मन्युषो कौतुसुक स्त्रियां मन्युषो कौतुसुक स्त्रियां मन्युषो कौतुसुक स्त्रियां वैरम विरोधो विद्वेषो मन्युषो कौतुसुक स्त्रियां वैरं विरोधो विद्वेषो मन्युषो कौतुसुक स्त्रियां वैरम विरोधो विद्वेषो मन्युषो कौतुसुक स्त्रियां वैरं विरोधो विद्वेषो मन्युषो कौतुसुक स्त्रियां पश्चात्तापोनुतापश्च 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 विप्रतिसार इत्यपि विप्रतिसार इत्यपि विप्रतिसार इत्यपि विप्रतिसार इत्यपि पश्चात्तापोनुतापश्च विप्रतिसार इत्यपि पश्चात्तापोनुतापश्च विप्रतिसार इत्यपि